सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। एकदा कश्चन साधुः कस्यचित् वृक्षस्य अधः ध्याने मग्नः आसीत्। तदा तत्र कश्चन पुरुषः आगत्य तं पृष्टवान्, महात्मन्, वृन्दावनधाम कियत् दूरे अस्ति? कियान् समयः अपेक्ष्यते तत्र गन्तुम् इति। तस्य हस्तयोः यानपेटिकाद्वयम् आसीत्। शिरसि अपि एका पोटलिका आसीत्। साधुपुरुषः अवदत्, 3 घण्टाः अपेक्षिताः इति। किञ्चित् समयानन्तरम् अपरः यात्री एकेन हस्तेन पुत्रम् अपरेण हस्तेन पत्नीं च गृहीत्वा तत्र आगतवान्। सः अपि पृष्टवान्, स्वामिन्, वृन्दावनधाम गन्तुं कियान् समयः अपेक्ष्येत इति। साधुः उक्तवान्, होराद्वयम् अपेक्षितम् इति। ततः सः जनः निर्गतः। ततः कश्चन वृद्धः आगत्य तदेव पृष्टवान्। तदा साधुपुरुषः अकथयत्, 1 होरा अपेक्ष्यते इति। सः वृद्धः अपि गतवान्। सम्मुखे कश्चन सज्जनः आसीत्। सः एतेषां सम्भाषणं श्रुत्वा साधुपुरुषं पृष्टवान्, महाभाग, किमर्थं भवान् विभिन्नानि उत्तराणि उक्तवान्? प्रथमपुरुषं भवान् उक्तवान्, होरात्रयम् अपेक्षितम् इति। द्वितीयं पुरुषं भवान् अकथयत् यत् होराद्वयम् अपेक्षितम् इति। तृतीयः तु आसीत् वृद्धः। तम् उद्दिश्य भवता भणितम् 1 होरा अपेक्षिता इति। किमर्थम् एवम्? तदा साधुपुरुषः विवृतवान्, प्रथमपुरुषस्य शिरसि एका पोटलिका आसीत्। तस्यां पूर्वजन्मकृतानि पापानि, पेटिकायाम् अहं गन्तुं शक्नोमि वा न वा संशयः च आसीत्। द्वितीयस्य मनसि मम पत्नी मम पुत्रः इति ममत्वम् आसीत्। तृतीयः वृद्धः रिक्तहस्ततया आगतवान्। तस्य मनसि अहङ्कारः, ममत्वं, भौतिकासक्तिः वा न आसीत्। श्रीकृष्णं प्रति सम्पूर्णविश्वासः आसीत्। यः भौतिकासक्तिं विना ममत्वं विना च वृन्दावनं गन्तुम् इच्छति, सः एव श्रीकृष्णदर्शनं कर्तुम् अर्हः। अतः मया तत्तज्जनयोग्यतानुगुणम् उत्तरम् उक्तम् इति।